वयं राष्ट्रे जाग्रयाम पुरोहिताः। अयं विषयः राष्ट्रनिर्माणस्य कृते बहु प्रेरणाप्रदः अस्ति। सत्यं राष्ट्रनिर्माणाय एकस्य प्रयासेन कार्यं न सिद्ध्यति। राष्ट्रनिर्माणार्थं सर्वेषां जनानां त्यागस्य कर्तव्यसंपादनस्य आवश्यकता वर्तते। यतो हि राष्ट्रमेकेन न भवति, राष्ट्रम् अनेकेषां समष्टिरूपं। राष्ट्रस्य कल्याणार्थं समेषां योगदानम् आवश्यकं भवति। राष्ट्रनिर्माणाय सर्वे जागरूकाः भवेयुः। सर्वे स्वस्वक्षेत्रे स्वकीयम् उत्तरदायित्वम् उद्वहन्तः त्यागपुत्रसमर्पितभावनया कार्यं सम्पादयन्तः। सर्वे स्वस्वक्षेत्रे नैष्ठिकहृदयेन पूतमनसा सद्भावनया अहिंसया समता दृष्ट्या कार्ये निवर्तमानाः सन्तः। स्वकर्तव्यं पालयन्तः पालयमानाः आत्मसन्तोषाय जगतः हिताय आत्मनः मोक्षाय च स्वराष्ट्रं सर्वोपरि कारयितुं चेष्टां कुर्वन्तः जागरूकाः भवेयुः। पूर्वमेव भारतस्य विश्वपरिवारे उत्कृष्टं नाम नासीत्। भारतम् एकं सेवकं राष्ट्रम् आसीत्। भारतस्य अस्मिता नासीत्। भारतं सर्वदा आक्रमणकारिभिः आक्रान्तम्, अन्येषां शासनेन चालितमासीत्। अत्र गणतन्त्रं नासीत्, अस्य सार्वभौमत्वं नासीत्। अत्र भाषणस्य स्वतन्त्रता नासीत्, वाग्व्यवहारस्य स्वतन्त्रता नासीत्, शिक्षायां स्वतन्त्रता नासीत्, पर्वपर्वाणिषु स्वतन्त्रता नासीत्, शिक्षायां स्वतन्त्रता नासीत्, परतन्त्रतायां सर्वे कष्टं स्वीकुर्वन्तः जीवमानाः आसन्। अधुना तादृशी स्थितिर्नास्ति। आन्तर्जातिकक्षेत्रे आण्विकक्षेत्रे प्रतिरक्षाक्षेत्रे शैक्षिकक्षेत्रे वाणिज्यक्षेत्रे विश्वदर्शनक्षेत्रे शिक्षाक्षेत्रे भारतं सर्वेषु देशेषु प्रथमदशसु समयाति। गणनानुसारं भारतस्य स्थानं फ्रान्स् देशस्य पूर्वं समयाति। एतत् सर्वं भारते निवसतां कोटिकोटिजनतानां प्रयासस्य पुण्यफलम् अस्ति। सर्वे यदि सम्मिलिताः सन्तः
संभूय स्वेषु स्वेषु संघेषु कार्यक्षेत्रेषु कर्मनिरताः सन्तः कार्यं कुर्वाणाः भविष्यन्ति तर्हि भारतस्य प्रतिपदम् उन्नतिर्भविष्यति इति नास्ति सन्देहस्य लेशावकाशः। समयः आगतः सर्वे स्वचेष्टया स्वकीयं राष्ट्रं विश्वदरबारे प्रतिष्ठातुं प्रयत्नशीलाः भवन्तु, आत्मनः कल्याणं कुर्वन्तु, प्रथमं आत्मनः उत्थानं कुर्वन्तु, परिवारस्य उत्थानं कुर्वन्तु। अनेन समाजस्य देशस्य कल्याणं स्वतः भविष्यति, कल्याणं स्वतः भविष्यति। यदि वयम् उत्तरदायित्वविहीनाः भविष्यामः, स्वकीयकार्येभ्यः प्रमादं करिष्यामः, स्वार्थाय कार्यं करिष्यामः, विकासाय कार्यं न करिष्यामः, अपरेषाम् अहिंसायै कार्यं करिष्यामः, अपरेषाम् अनिष्टाय कार्यं करिष्यामः, तर्हि उन्नतेः बहु दूरं गमिष्यामः। समयः समागतः अन्यानि कार्याणि न चिन्तयित्वा आत्मनः कल्याणविषये चिन्तां कृत्वा स्वकीयं प्रदत्तं कर्तव्यं निष्ठापूर्वकं सम्पादयित्वा अग्रे सर्वदा प्रग्रसराः भूत्वा प्रतिपदम् उन्नतेः सोपानम् अधिरोहणं कुर्वन्तु इति आशा क्रियते। अनेन जागरूकतया, अनया जागरूकतया सर्वेषां कल्याणं निहितं भविष्यति इति आशां कृत्वा अहं विररामि। राष्ट्रे वयं सर्वे पुरोहिताः रूपेण जागरयामः, अनेन अस्माकं देशस्य सर्वेषां कल्याणं भविष्यति। नमो नमः।